वार्तालापं कुर्वन् आसन् अद्यापि कर्णाटकप्रदेशस्य मुत्तरनामक ग्रामे आबालवृद्धवनिता सर्वे संस्कृतभाषायाम् एव वार्तालापं कुर्वन्ति। अमेरिकायाः स्थित नासा वैज्ञानिकाः अध्ययेन ज्ञातं यत् सङ्गणकम् एतस्य व्यापकरूपेण व्यवहारार्थं संस्कृतभाषा सर्वादौ उपयोगी इति। संस्कृतभाषायां व्याकरणस्य प्रणेता महर्षि पाणिनिः अष्टाध्यायः भवभूतिः रचितं नाट्यशास्त्रं कालिदासस्य रचना समूहं तथा अन्यत् पतंजलि जैमिनी गौतम इत्यादि ऋषिणां रचित षड्दर्शनादि संस्कृतभाषायां प्रणीतम्।